नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात्तात्मासि नित्यं रतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानम् अवशिष्यम् अवपश्चातात् अवःपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वातात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वां मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठते सर्वं जगदिदं त्वयि लयमेक्षते सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलोः नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽशीनित्यं त्वं शक्तित्रयात्मकः त्वां योगिनोऽध्यायन्तीत्यं त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरो मां गणादिं पूर्वमुच्चार्य वर्णादिस्तदन्तरम् अनुश्वारः परतरः अर्धेन्दुलशितं तारेण रुद्धम् एतत्तव मनोश्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुत्वत्वररूपम् नादः सन्धानम् संहिता सन्धिः सैखा गणेशविद्या गणगरिभिः निद्रित गायति छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशां मङ्गुषधारिणं रथं च वरदं हस्तिर्विप्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तपाशं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्बिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्वादौ प्रकृतेः पुरुषात्मकम् एवं ध्यायति यो नित्यं स योगी योगिनाम्बरः नमो प्रातपदये नमो गणपतये नमः प्रमथपदये नमोऽस्ते स्थूलम्बोदरायै कदन्ताय विघ्ननाशिने शिवसुताय श्री भरतमूर्तये नमो नमः श्रीमन्महागणाधिपतये नमो नमः।